भागवतम प्रथम स्कंद अथ दशमाध्याय शौनक उवाच हत्वा सरिक्तस्पृध आततायिनो युधिष्ठिरो धर्म भृतां वरिष्ठः सहानुजैः प्रत्यवरुद्ध भोजनः कथं प्रवृत्तं किमकारसीत् ततः सूत उवाच वंसं कुरोर्वंस वाग्निर्निर्हतं संरोहयित्वा भवभावनो हरिः निवेशयित्वा निजराज्य ईश्वरो युधिष्ठिरं प्रीतमना बभूवः निशम्य भीष्मक्तमथाच्युतोक्तं प्रवृत्त विज्ञान विभूत विभ्रमः ससास गामीन्द्र इवाजिताश्रयः परिधुप्यास्तमनुजानुवर्तितः कामं बबर्ष पर्जन्यः सर्वकामदुघामहि शिशिचुः स्म व्रजान् गावः पयस्योद्धोसतिर्मुदा नदः समुद्रः गिरयः स वनस्पतिभिरुदः फलन्तोऽस्य धयः सर्वः काममन्व्रेतु तस्य वै नाधयो व्याधयः क्लेशा दैवभूतात्महेतवः अजातशत्रा बभवन् जन्तूनां राज्ञिकर्हि चेत् ऊषित्वा हस्तिनापूरे मासान् कतिपयान् हरिः सुहृदं च विशोकाय स्वशुश्च प्रियकाम्यया आम्यन्त्र चाभ्यनुज्ञातः परिष्वज्याभिवाद्यतम् आरुरोह रथं कैश्चित् परिसोक्तोऽभिवादितः सुभद्रा द्रौपदी कुन्ती विराटतनया तथा गान्धारी धृतराष्ट्रश्च युयुत्सूर्गौ तमौजमौ बृकोदरश्च धौमाश्च स्त्रियो मत्स्यासुतादयः नास्ये हीरे विमोह्यन्तो वीरहं सार्ङ्गधनवनः सत्सङ्गान्मुक्त दुःसङ्गो हातुं नोत्सहते बुधः कीर्त्यमानं यशो यस्य सकृदाकर्ण्यरोचनं तस्मिन्नस्तधियः पार्थ सहेरन् वीरहं कथं दर्शनस्पर्श संलाप शयनासन भोजनैः सर्वे तेनिमिषैर चिन्ता मनोद्रुतचेतसः विक्षन्तः स्नेह सम्बन्धा विचलेस्तुत्र तत्र न्यारुद्धन्नुद्गलाबाष्पौ मत्कण्ठ्या देवकी सुतेः निर्यात्यगारान्नो भद्र मिति साम्बान्धवस्त्रियः मृदङ्गशङ्खभैर्यश्च वीणापानवगोमुखः धुन्धुर्यानकघण्टाद्या निर्दुन्दुभयतस्तथा प्रासादशिखरारूढः कुरु नार्यो दिदृक्षया बुभुषुः कुसुमे कृष्णं प्रेम वीडास्मिते क्षणः सीतातपत्रं जग्राह मुक्ता दामा विभूषितं रत्नदण्डं गुडाकेशः प्रियः प्रियतमस्यः उद्भवः सात्यकिश्चैव व्यजने परमाद्भुते विकीर्यमाणः कुसुमे रेजे मधुपतिः पथि अश्रूयन्त्याशिषः सत्यस्तत्र तत्र द्विजैरितः नानुरूपाणुरूपाश्च निर्गुणस्य गुणात्मनः अन्योन्यामासित् सञ्जल्प उत्तमश्लोकचेतसां कौरवेन्द्रपुरस्त्रीणां सर्वश्रुतिमनोहरः स वै किलायां पुरुषः पुरातनो य एक आसीद विशेष आत्मनि अग्रे गुणेभ्यो जगदात्मनीश्वरे निमीलितात्मन्निशिसुप्तशक्तिषु स एव भूयो निजवीर्यचोदितां स्वजीवमायां प्रकृतिं सिसृक्षतिम् अनामरूपात्मनिरूपनामनि विधित् समानोऽनुससारशास्त्रकृत् स वा अयं यत्पदमत्र शूरयोर्जितेन्द्रियानिर्जितमात्मरीश्वनः पश्यन्ति भक्त्योत्कलितामलात्मना नन्वेषसत्त्वं परिमाष्टुर्मर्हति स वा अयं सख्यनुगीतसत्कथो वेदेषु गुह्येषु च गुह्यवादिभिः य एक ईशो जगदात्मलीलया सृजत्यवत्यत्ति न तत्र सज्जते यदा ह्यधर्मेण तमो धियो नृपा जीवन्ति तत्रैष हि सत्त्वत किल धत्ते भगं सत्यमृतं दयां यशो
भवाय रूपाणि दधदि युगे युगे। अहम् अलम् श्लाघ्यतमम् यदोः कुल महो अलम् पुण्यतमम् मधुर्वनम्। यदेश पुंसा मृषवः श्रियः पति स्वजन्मना चक्रमणेन चाञ्चति। अहो वत सर्य ससस्तिरस्करी कुशस्थली पुण्य यशस्करी भुवः। पश्यन्ति नित्यं यदनुग्रहे सितं स्मितावलोकं स्वपतिं स्म यत् प्रजाः। नूनं प्रतस्नानहुता दिनेश्वरः समर्चितो यः स गृहीत पाणिभिः। पिबन्ति यः सख्यधरामृतं मुहुर्व्रजस्त्रियः सां मुहुर्यदाशयः। या वीर्यशुल्केन ऋतः स्वयंवरे प्रमथ्य चैद्य प्रमुखान् हि सुस्मिणः। प्रद्युन्मसाम्बाम्बुसस्तादयोपरा यश्चारिता भौम बधे सहस्रशः। इतः परं स्त्रीत्वमपास्तपेशलं निरस्तशौचं वत साधु कुर्वते। यासां गृहात् पुष्करलोचनः पतिर्न जात्वपेत्य रीतिभिर्हृति स्पृशन्। एवं विधा गदन्तीनां स गिरः पुरुयोषितां निरीक्षणे नाभिनन्दन् सस्मितेन ययो हरिः। अजातशत्रुः प्रीतनां गोपीथाय मधुद्विषः परेभ्यः सङ्कितः स्नेहात् प्रायुङ्क्त चतुरङ्गिणीम्। अथा दुरागतान् सौरिः कौरवान् विरहातुरान् संनिर्वृत्य दृढं स्निग्धान् प्रायात् स्वनगरीं प्रियेहि। कुरु जाङ्गालपाञ्चालान् शूरसेनान् सयामुनान् ब्रह्मवर्तं कुरुक्षेत्रं मत्स्यान् सारस्वतानथ। मरुधन्वमतिक्रम्य सौवीराभिरयोः परान् आनर्तान् भार्गवौ गाच्छन् तबाहो मनमाग्विभुः। तत्र तत्र तत्रैतिर्हरिः प्रत्युद्यतार्हणः। सायं भेजे दिशं पश्चात् गविष्ठौ गां गतस्तदा। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषोप्याख्याने श्रीकृष्णद्वारकागमनं नाम दशमोऽध्यायः।